श्री हरिशरणं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनीदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। श्रीकृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रम विभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। तस्मादेकेन मनसा भगवान् सात्वतं पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। जदनुध्यासिना युक्तः कर्मग्रन्थि निबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिं। शुश्रूषो श्रद्धानस्य वासुदेव कथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थ निषेवणा। सूत महामुनि शौनकादि ऋषियों से कहते हैं, हे ऋषियों, यही कारण है कि अपने अपने वर्ण तथा आश्रम के अनुसार मनुष्य जो धर्म का अनुष्ठान करते हैं उसकी पूर्ण सिद्धि इसी में है कि भगवान प्रसन्न हो। इसलिए एकाग्र मन से भक्तवत्सल भगवान की ही नित्य निरंतर श्रवण कीर्तन ध्यान और आराधन करना चाहिए। कर्मों की गांठ बड़ी कड़ी है। विचारवान पुरुष भगवान के चिंतन की तलवार से उस गांठ को काट डालते हैं। तब भला ऐसा कौन पुरुष होगा जो भगवान की लीला कथा में प्रेम न करे। शौनकादि ऋषियों, पवित्र तीर्थों का सेवन करने से महत् सेवा, तदनंतर श्रवण की इच्छा, फिर श्रद्धा, तत्पश्चात भगवत कथा में रुचि होती है। श्रीधर स्वामी विरचिता भावार्थ दीपिका टीका। धर्मस्य फलं भक्तिर नार्थ कामादिकम इति ममर्थमुपोपाद्योपसंहरति अत इति। हे द्विजश्रेष्ठाः, हरितोषणं हरेर आराधनं संसिद्धि फलम्। यस्मच्च भक्तिहीनो धर्मः केवलं श्रम एव, तस्मात् भक्ति प्रधान एव धर्मोनुष्ठेय इति आह। तस्मात् इति एकैनैकाग्रेण मनसा भक्तिरहित धर्मः केवलं श्रम एवेति प्रपंचितम्। इदानीं तु भक्तेर मुक्तिफलत्वं प्रपंचयति यत् इति। यस्यानुध्यानं शैवासिखङ्गस्तेन युक्ताः विवेकिनो ग्रन्थिं अहङ्कारं निबध्नति। यत् कर्म तच्छिन्दन्ति तस्य कथायां रतिं को न कुर्यात्। ननु सत्यमेव कर्मं निर्मूलनी हरिकथा रतिः, तथापि तस्यां रुचिर्नोत्पद्यते। किं कूर्मः तत्राह शुश्रूषोः इति। पुण्यतीर्थ निषेवनात् निष्पापस्य महोत्सेवा स्यात्, तथा च तद्धर्म श्रद्धा ततः श्रवणेच्छा तत रुचिः स्यात् इति अर्थः। अथ श्रीमज्जीव गोस्वामी कृत क्रम संदर्भः। तदेवं श्रुतगृहीतया मुनयः श्रद्दधाना इति पदत्रयेण तस्याएव भक्तेर दौर्लभ्यं दर्शितं। सद्गुरोः सकाशात् वेदान्ता च खिलशास्त्र अखिलशास्त्र विचार श्रवण द्वारा यदि शावश्यक परम कर्तव्यत्वेन ज्ञायते, पुनश्च भगवान् ब्रह्मकार्येन त्रिरन्वीक्ष्य मनीषया तदध्यवश्यत्कूटस्थो रतिरात्मन जतो भवेत् इति। बत यदि विपरीत भावन त्याजकौ
मननयोग्यता मननाभिनिवेशो स्यातां ततः श्रद्धानैः सा भक्तिरूपासनद्वारा लभ्यते इति। अतः श्रुतिरपि तदर्थम् अगृह्णाति। आत्मा वा अरे द्रष्टव्यः श्रोत्रव्य मंतव्य निदिध्यासितव्यश्च इति। अत्र निदिध्यासनम् उपासनम् दर्शनं साक्षात्कार उच्यते। सा चैवं दुर्लभा भक्तिः श्रीहरितोषणे प्रयुक्तात् स्वाभाविक धर्माद्यपि तत् लभ्यते। तस्मात् हरितोषणम् एव तस्य परमं फलम् इति आह अत इति। स्वनुष्ठितस्य बहुप्रयत्नेनानिच्छिद्र मुपर्जितस्येति तुच्छे स्वर्गादिफले तत्प्रयोग अतीव युक्त इति भावः। तस्मात् इति तैर्व्याख्यातं तत्र भक्तिर्विहीन इति। भक्तिः श्रवणादि रुचि तद्विहीन तदनुत्पादक इति अर्थः। तस्मात् भक्ति प्रधान इति भक्ति श्रवणादि रुचि इति अर्थः। यद्वा यद्येवं श्री हरिसंतोषकस्यापि धर्मस्य फलं श्रवणादि रुचिलक्षणा भक्तिरेव तत्प्रवर्तिताश्च ज्ञान वैराग्यादि गुणा इत्यायातम्। तदा साक्षात् श्रवणादि रूपा भक्तिरेव कर्तव्या। किं तत्तदाग्रहेणेत्याह तस्मात् इति। एकेन कर्माद्याग्रह शून्येन श्रवणम् अत्र नाम गुणादीनां तथा कीर्तनं च तत्र चान्तीव भूमिका पर्यन्तां सुगमां शैलीं वक्तुं धर्म्यादि कष्ट निरपेक्षेण युक्तिमात्रेण तत्प्रथम भूमिकां श्री हरिकथा रुचिमुत्पादकयन् तस्य गुणं स्मारयति जत् इति। कोविदा विवेकिनः युक्ताः संयतचित्ताः यस्य हरेः अनुध्यानं चिन्तनमात्रं शैवासी खड्गः तेन ग्रन्थिं नानादेहेषु अहङ्कारं निबध्नाति यत्तत् कर्म चिन्तन्ति तस्यैव एवंभूतस्य परमदुःखात् उद्धर्तुः कथायां रतिं रुचिं को न कूर्यात्। शुश्रूषोः इति तैर्व्याख्यातं तत्र पुण्यतीर्थनिसेवनात् इति अभिरिति अयं अप्येको मार्गः स्यात्। ते पुनन्त्युरुकालेनत्यादीना सद्यः पुनन्त्युपस्पृष्टा इत्यादीनां च रुजुमार्गोऽप्यस्ति। अतएव यद्वा नन्वेवम् अपि तस्य कथारुचिर्मन्दभाग्यानां न जायते इत्याशङ्क्य तत्र सुगमोपायं वदन्ताम् आरभ्य नैष्ठिकभक्तिपर्यन्तां भक्तिं उपदिशति पञ्चभिः। तत्र शुश्रूषोः इति भुवि पुरुपुण्यतीर्थ सदनान्नुषयो विमदा इत्याद्यनुसारेण प्रायस्तत्र महत्संगो भवतीति। तदीय टीकानुमत्या च पुण्यतीर्थ निसेवनात् हेतो लब्ध्वा जदृच्छया या महत्सेवा तथा वासुदेव कथा रुचिः स्यात्। कार्यान्तरेणापि तीर्थे भ्रमतो महतां प्रायस्तत्र भ्रमतां तिष्ठतां वा दर्शन स्पर्शन संभाषणादि लक्षणा सेवा स्वतएव संपद्यते। तत्प्रभावेण तदीयाचरणे श्रद्धा भवति। ततः तदीय स्वाभाविक परस्पर भगवत कथायां किमेते संकथयन्ति तत् शृणोमीति तदिच्छा जायते। ततश्च तत्श्रवणेन तस्यां रुचिर्जायते इति क्रमः। तथा च महद्भ्य एव श्रुता झटिति कार्यकरीति भावः। तथा च श्री कपिलदेव वाक्यं शतां प्रसंगान् मम वीर्य संविदो भवन्ति हृत्कर्ण रसायनाः कथाः तज्जोषणादास्प्रवर्गवर्त्मनि श्रद्धा रतिर्भक्तिरनुक्रमिष्यति। जय श्री कृष्ण।